कर्माणि निर्दहति किन्तु च भक्तिभाजां गोविन्दमादिपुरुषं तमहं भजामि। यं क्रोधकामसहजप्रणयादिवेति वात्सल्यमोहगुरुगौरवसेव्यभावैः सञ्चिन्त्य तस्य सदृशीं तनुमापुरेते गोविन्दमादिपुरुषं तमहं भजामि। श्रियत्कान्ताकान्तः परमपुरुषः कल्पतरवो द्रुमा भूमिश्चिन्तामणिगणमयीतोऽयममृतम् तथा गानं नाट्यं गमनमपि वंशी प्रियसति चिदानन्दं ज्योतिः परमपि तदा स्वाद्यमपि च स यत्र क्षीराब्धिः स्रवति सुरविद्यश्च सुमहान् निमेषाद्वाक्यो वा प्रगति न हि यत्रापि समयः भजे श्वेतद्वीपं तमहमिहा गोलोकमिति यं विदन्तस्ते सन्तक्षिति विरलचारा कतिपये। ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम् चिन्तामणिप्रकरसद्मसुकल्पवृक्ष लक्षावृतेषु सुरवीरविपालयन्तम् लक्ष्मीसहस्रशतसम्भ्रमसेव्यमानम् गोविन्दमादिपुरुषं तमहं भजामि। वेणुं त्वनन्तमरविन्ददलायताक्षं बर्हावतं समसितां वदसुन्दराङ्गं कन्दर्पकोटिकम्